जय श्री गणेश. अथ तंत्रोक्त देवी सुक्तम्. नमो देव्यै महादेव्यै शिवायै सततं नमः. नमः प्रकृतिभद्रायै नियतां प्रणतां स्मतां. रौद्रायै नमो नित्यायै गौर्ये धात्रे नमो नमः. ज्योत्स्नाय चेन्द्ररूपण्ये सुखायै सततं नमः. कल्याणे प्रणता वृद्धे सिद्धे गुरुमो नमो नमः. नैऋत्ये भूवर्त्वा लक्ष्मे शर्वाण्ये ते नमो नमः. दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यातायै तथैव कृष्णायै धूम्रायै सतं नमः. अतिसौम्यम् अतिरौद्रायै नतस्तस्ते नमो नमः. नमो जगत्प्रतिष्ठायै देवे कृत्ते नमो नमः. या देवी सर्वभूतेषु विष्णुमायेति शब्दिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु चैतन्य अभियते. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु निद्रारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु छायारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु जातिरूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु लज्जारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता. नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु
कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्य व्याप्तिदेव्यै नमो नमः। चित्तिरूपेण कृत् मेदत्वाप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सूरैर्पूरभिष्टश्रयता तथा सूरेन्द्रेण गुणेषु सेविता करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। या साम्प्रतच्चौदैत्य तरस्मै विरिशा च सुरैर्नमस्यते करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। या च स्मृता तत्क्षणमेवान्तिना सर्वापदो भक्तिविनम्रमूर्तिः करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। शरणागतदीनार्थ परित्राणपरायणी सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तुते करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यं स्मद्वैरीविनाशनं करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। या च स्मृता तत्क्षणमेवान्तिना सर्वापदो भक्तिविनम्रमूर्तिः करोतु सानां शुभं हेतुरीश्वरी शुभानि भद्राण्यभियन्तु चापदः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रमी गुणमयी